युक्त मन्येत एतत् पश्यन् श्रीरन् दृङ् कृष्णस्तान् रथ शोपन् सन् प्रालयन्ति सृजन् व्रीरन् नुन्निसन्निविसन्नपि इन्द्रियाणिन्द्रियार्थेषु वर्तन्त इति धारयन् ब्रह्मन्दीधाय कर्माणि सङ्गं कर्ता करोति ये निरुच्येतेन समासपापेन पद्मपत्राभिनिदम्बसाम् कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिना कर्म कुर्वन्ति सङ्गं त्वत्तान्तमसुदये युक्तकर्मफलं त्वत्त्वा सन्ति नाप्नोति नैष्टिकम् अयुक्तकामकारेण फले सत्तु निबध्यते सर्वकर्माणि स मनसा सन्न्यासस्ते सुखाम्बसे नवसारे पुरे देहि नैव कुर्वन्न कारेते न कर्तुत्तं न कर्माणि लोकस्या सृजति प्रभो न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते।